ॐ नमो भगवते वासुदेवाय। चतुर्थस्कन्धः अथ अष्टाविंशतितमोऽध्यायः। नारद उवाच सैनिका भयनाम्नो ये बहिर्ष्मन्दिष्टकारिणः प्रज्वारकालकन्याभ्यां विचेरुरवमीममां त एकदातुरभसा पुरञ्जनि पुरीं नृप रुरुद्धुर्भौमभोगाढ्यं रजत्पन्नगपालितां कालकन्याभिबुभुजे पुरञ्जनपुरं बलात् यया बिभूतपुरुषः सद्यो निसारतामियात् तयोपभुज्यमानां वै यवना सर्वतो दिशं द्वार्भवी प्रविश्य सुहृदं प्रार्थयन् सकलां पुरीं तस्यां प्रपीड्यमानायाम् अभिमानी पुरञ्जनः अवापोरुविधां स्थापान् कुडुम्बी ममताकुलः कन्योपगूढो नष्टश्रीः कृपणो विषयात्मकः नष्टप्रज्ञो हृतैश्वर्यो गन्धर्वयच्चवनैर्बलाद् विशीर्णां स्वपुरीं वीक्ष्य प्रतिकुलाननादृतान् पुत्रान् पौत्रानुगामात्यान् अञ्जायां च गतः सौहृताम् आत्मानं कन्यया ग्रस्तं पञ्जाला नरिदूषितान् दुरन्दचिन्तमापन्नो न लेभे तत्प्रतिक्रियां कामानभिलषन्दीनो यादयामाश्च कन्ययां विगदात्मगतिस्नेहः पुत्रदाराश्च लालयन् गन्धर्वयवनाक्रान्तां कालकन्योपमर्दितां हातुं प्रचक्रमे राजा तां पूरिमणिकामदः भयनाम्नोऽग्रजो भ्राता प्रज्वार प्रत्युपस्थितः ददाह तां पुरीं कृत्स्नां भ्रातुप्रियचिकीर्षयां तस्यां सन्दह्यमानायां सौपौर्यपरिचद्दः कौटुम्बिककुटुम्बिन्या उपादप्यदसान्वयः यवनोपरुद्धाय धनो ग्रस्तायां कालकन्ययां पुर्यां प्रज्वार संसृष्टः पुरपालनोन्वदप्यद न शेके सोविधुं तत्र पुरुकृच्छ्रोरुवेपदुः गन्धुमैचत्तदो वृक्ष कोडिरादिवसानलाद् शिथिलावयवो यर्हि गन्धर्वैहृदपौरुषः यवनैररीबिजाजन्नुरपुरन्धोरुरोधः दुरित्यः पुत्रपौत्रांश्च जामि जामात्य पार्षदान् स्वत्वा विशिष्टं यत्किञ्चित् गृहकोशपरिच्छदम् अहं ममेदि स्वीकृत्य गृहेषु कुदमिर्गृही दद्यौ प्रमदया दीनो विप्रयोग उपस्थिते लोकान्तरं गतवती मय्यनाथा कुटुम्बिनी वर्तिष्यते कथं त्वेषा बालकाननुशोचति न मय्यनाशिदे भुङ्क्ते नास्नादे स्नादिमत्परां मयि रुष्टे सुसंस्त्रस्ता भर्श्रीयदवाग्भयाल् प्रबोधयदि मा विज्ञं व्यूषिदे शोककर्षिता वर्त्मैदद्गृहमेधीयं वीरसुरपि नैष्यति कथं नु दारगादीना दारकीर्वा परायणाः वर्तिष्यन्ते मयि गदे भिन्ननाव इवो दधौ एवं कृपणया बुद्ध्या शोचन्दमददर्हणं ग्रहीतुं कृतधीरेण भयनामाभ्यपद्यत पशुवद्यवनैरेष नीयमानस्वकं क्षयम् अन्वद्रवन्ननुपधा शोचन्तो मृगमातुराः पुरीं विहायोपगत उपरुद्धो भुजङ्गमः यदा तमेवानुपुरी विशीर्णा प्रकृतिं गतां विकृष्यमाणप्रसभं यवनेन बलीयसां नाविन्दत्तमसाविष्टः सखायं सुकृतं पुरः तं यज्ञपरवोनेन संज्ञप्तो ये दयानुलां गुढाशैश्चिदुक्रुद्धाः स्मरन्दोमीवमस्य तत् अनन्दपारे तमसि मग्नो नष्टस्मृतिः समाः शाश्वतीरनुभूयार्तिं प्रमदा सङ्गुदूषितः तामेव मनसा गृह्णन् बभूव प्रमदोत्तमाम् अनन्तरं विदर्भ्यस्य राजसिंहस्य वेश्मनि
उपयेमे वीर्यपणां वैदर्भीमलयध्वजः युधिर्निर्जित्य राजन्यान् पाण्ड्यपरपुरञ्जयः तस्यां स यजनयाश्चक्र आत्मजामसि ते क्षणां यवीयस सप्तसुतान् सप्तद्रविडभूभृदः एकैकस्याभवत्तेषां राजन्नर्बुदमर्बुदं भोक्ष्यते यद्वश्यधरैर्महीमन्वन्दरं परम् अगस्त्य प्राग्दुरिधरमुपम् उपयेमधृतव्रतां यस्यां दृढच्युतो जात इत्मवामोत्मजो मुनिः विभज्यत्तनयेभ्य क्ष्मां राजर्षिर्मलयध्वजः आरिरादद्दिषु कृष्णं स जगामकुलाचलं हित्वा गृहान् सुतान् भोगान् वैदर्भीमधिरेक्षणाम् अन्वधावद पाण्ड्येशं ज्योत्स्नेव रजनीकरं तत्र चन्द्रवसा नाम ताम्रपर्णी वडोदगा तत्पुण्यसलिलैर्नित्यम् उभयात्रात्मनो मृजन् कन्दाष्टिर्भिर्मूलफलैः पुष्पणैर्स्यत्र नोदगैः वर्तमानशनैर्गात्र कर्शनं तप आस्थितः शीतोष्णवादवर्षाणि क्षुत्पिपासे प्रिया प्रिये सुखदुःखे इति द्वन्द्वानि अजयस्तम्मदर्शनः तपसा विद्यया पक्वं कषायो नियमरैमैः युयुजे ब्रह्मणात्मानं विजिदाक्षानिलशयः आस्ते स्थारुणि वैकत्र दिव्यं वर्षशतं स्थिरः वासुदेवे भगवति ज्ञान्यद्वेदोद्वहन् रतिं सवापकतयात्मानं व्यतिरिक्तयात्मनि विद्वान् स्वप्न इवामर्श साक्षिणं विररामः साक्षात् भगवतोक्तेन गुरुणा हरिणा नृप विशुद्धज्ञानदीपेन स्फुरदा विश्वतोमुखं परे ब्रह्मणि चात्मानं परं ब्रह्मदातात्मनि वीक्षमाणो विहायेषाम् अस्मादुत्पररामः पदिं परमधर्मज्ञं वैदर्भीमलयध्वजं प्रेम्णा पर्यच्चरद्विद्वा भोगान् सापति देवता क्षीरवासा प्रदक्षामा वेणीभूतशिरोरुहा भवावुपपतिं शान्ता शिखा शान्तमिवानलम् अजानदी प्रियतमं यदोपरदमङ्गना सुस्थिरासनमासाद्य यथा पूर्वम् उपारचरत् यदा नोपलभेदाङ्क्राम् ऊष्माणं पर्युरर्चति आसीत् संविघ्नहृदया योधभ्रष्टा मृगी यथा आत्मानं शोचति दीनं बन्धुं विक्लवाश्रुभिः स्तनावासिच्य विपिने सुस्वरं पररुरोदथा उत्तिष्ठोत्तिष्ठ राजर्षे इमामुदधि मेखलां दस्युभ्य क्षत्रबन्धुभ्यो बिभ्यतीं पातुमर्हसीम् एवं विलपति बाला विपिनेऽनुगदापतिं पतिता पादयोर्भ्रतुर् उद्धत्य शृण्यवर्तयद् चिदिं दारुमयीं चित्वा तस्यां प्रत्युक्कळेबरम् आदीप्यच्चानुमरणे विलपन्ती मनोददे तत्र पूर्वतरः कश्चित् सखा ब्राह्मण आत्मवान् सान्द्वयन् वल्गुना साम्ना तामाकरुदतीं प्रभो ब्राह्मण उवाच का त्वं कस्यासि को वायं शयानो यस्य शोचसि जानासि किं सखायं मां येनाग्रे विचचर्तः अविस्मरसि चात्मानम् अविज्ञातसखं सखे हित्वा मां पदमन्विच्छन् भौमभोगरतो गतः हंसावहं चत्वरं चार्य सखायौ मानसायनौ अभूतामन्दरावौकः सहस्रपरिवत्सरान् सत्वं विहाय मां बन्धो गदो ग्राम्यमधिर्महीं विचरन् पद्मदर्श्रीयै कयाचिर्निर्मिदं स्त्रियां पञ्जारामं नवद्वारम् एकपालं त्रिकोष्टकं षट्कुलं पञ्चविपणं पञ्चप्रकृतिस्त्रीदवं पञ्चेन्द्रियार्था आरामा द्वारप्राणा नव प्रभो तेजोबनानि कोष्ठानि कुलमिन्द्रियसङ्ग्रहकां विपणस्तु क्रियाशक्तिर्भूतप्रकृतिरव्यया शक्तिर्दीश पुमां तत्र प्रविष्टो नावबुध्यते
तस्मिन् त्वं रामया पृष्टो रममाणो श्रुतस्मृतिः तत्सङ्गादीदृशीं प्राप्तो दशां तां पीयसीं प्रभो न त्वं विदर्भदुहिता नायं वीरः सुहृत्तव न पदिस्त्वं पुरञ्जन्य रुद्धो नवमुखे यया माया केशा मया सृष्टा यत्पुमां संस्त्रियं सतीं मन्यसेनो भयं यद्वै हंसौ पश्यावयोर्गतिम् अहं भवान् न चान्यस्त्वं त्वमेवाहं विचक्ष्वभोः नश्यौ पश्यन्ति कवयः छिद्रं जातु मनोमनागभिः नाथा पुरुष आत्मानम् एकमादर्श चक्षुषोः द्वित्वा भूतमवेक्षदा तदैवान्तरमावयोः एवं समानसो हंसो हंसेन प्रतिबोधितः स्वस्तस्तद्वद्भिचारेण नष्टामाव पुनः स्मृतिं बहिर्ष्मन्येतदध्यात्मनं परोक्षेण प्रदर्शितं यत्परोक्षप्रियो देवो भगवान् विश्वभावनक इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पुरञ्जनोपाख्याने अष्टाविंशतितमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।